कालो विनायकः। शिवार्कमुनिदीदितायाः ये मान्त्रवर्णिकमेव च गीयते इत्यस्मात् अग्रिमः अध्येष्यामः। ह्यः शिवार्कमणिदीपिका अध्येतुं न शकितम् अस्माभिः। प्रणम्यन्ते स्वामी चरण नारायण प्रणम्यन्ते स्वामिपाद। नारायण नारायण। तस्य PDF अपलोड क्रियताम्। स्वामी चरण इदानीम् अहं बहिरस्मि स्वामी चरण। अच्छा तावद् ये पुस्तकात् मम पार्श्वे पुस्तकं वर्तते। जी अत्र कोलाहल जायते स्वामी। नारायण नारायण। तो तावत् प्रपञ्चसारः पठ्यते भावी भट्टजी। जी स्वामी चरण। प्रपञ्चसारः षष्ठश्लोकपर्यन्तं पठितमासीत्। नैव स्वामी चरण तृतीयपटलस्य प्रथमः श्लोकः इदानीं। अत्र तृतीयस्य प्रथमः श्लोकः जी विवर्ण विवरणक्रमदीपिकायां तृतीयपटलस्य प्रथमः श्लोकः। जी स्वामी। तृतीयपटलस्य प्रथमः श्लोकः किं वर्तते? PDF अतो भयात्मका वर्णाः अस्मिन् वर्णविभागः। ये सद्योजात शिशोः रुरुदिशोः मूलाधारात् उदगच्छन्ति वाक् पश्यन्त्यादि मध्यमादिक्रमेण वैखरी दशां प्राप्नोति। तो यतो हि तत्र वर्णादीनां स्फुटतया अभिव्यक्तिः नास्ति, अतएव तत्र अव्यक्ता वाक् यावत्तु सर्वव्यापकत्वात् तत्र वर्तते। यस्तमस्त्वां वाचम अव्यक्तां हिमकुंदेन्दुरु सा अव्यक्ता वाक् परात्मिका वाक् मूलाधारे यथावत् वर्तते आब्रह्म चीकान्तानाम्। अथो उभयात्मका वर्णा स्युरग्नि सोम वेदतः स एव स्युत्रदा भूयः सोमेनाविनि विभागतः। तो तदनन्तरम् उपरि गच्छति सा वाक् यदानीं वर्णात्मिका वर्ण अकारादिरूपेण वर्णानां स्फुटत्वं गच्छति सा एव वाक् वर्णात्मिका सती त्रिप्रकारा भवति। सोमात्मिका, सूर्यात्मिका, वन्यात्मिका च। सैव तयैव स्युत्रिदा भूयः सोमाग्नि विभागतः। वर्णाः अग्निसोमभेदेन अग्निभेदेन ये सोमभेदेन स्वराः और अग्निभेदेन ऊष्माणादयः
एवं वर्ण निष्पत्ति प्रकारम अविधाय तद्विभूति कथनाय तृतीय पटलारंभः। एतावता द्वितीये अभिव्यक्ति वर्णानाम अभिव्यक्ति कथम भवति इति प्रतिपादितम्। एवं वर्ण निष्पत्ति प्रकारम अविधाय तद्विभूति कथनाय तृतीय पटलारंभः। अत इति अथ शब्दो हेत्वर्थः। यस्मात् प्राप्त चिदग्निन्दु भावात् शक्य शक्ति अमृतत्वात् दीधिते जाता वर्णाः तस्मात् तत्र हेतु हेतुमद्भावः अपि क्वचित् अथ पदस्य अर्थः भवति। अत्र हेतु इत्यस्मिन् भावे अर्थः इति प्रयुक्तम्, अथ शब्दः प्रयुक्तम्। तो हेतुः किम्? यस्मात् प्राप्त चिदग्निन्दु भावात् शक्त्यमृत दीधितेः जाता वर्णाः तस्मात् कारणात् वर्णाः उभयात्मकाः और अग्निशोम भेदतः उभयात्मिका, अग्निशोम और सूर्य भेदतः सोमेन त्रिधा भूय एव तैव स्यो भूयः सोमेन सोम इनः सूर्यः अग्निविभागकः। इदानीमस्य प्रयोगक्रमदीपिका दीयते। पटल संगतिम आह एवमिति वर्ण निष्पत्ति प्रकारम इति यद्यपि यूयम अक्षर संभूता सर्वानित्थम उवाच प्रकृति पुरुषश्चैव इति वागर्थ रूपतया प्रकृतस्याक्षरस्योक्त सर्वात्म उपपत्तये तथा साधकादि शरीरंतार्थम शोत्पत्तिस्तदभिव्यांग्या मात्रिका वर्णांता शब्दांशोत्पत्तिश्चाभिहिता किंतु तत्रार्थम शब्दाप्तिस्तत्त्वानां विश्वव्यापीतया विधाने नोक्तैव शब्दांश व्याप्तिरेव त्विदानीं व्यक्तव्येत्यम् अभिधानं सद्विभूति कथनायेति तेषां निष्पन्नानां वर्णानां विभूतिरग्नि सोमादिरूपेण व्याप्तिः यदिह वर्णानाम् ईरणादिकथनं तदपि व्याप्त्यन्तराविष्करणार्थम् एव व्याप्तिश्च विद्यमानानाम् एवेति स्थित्यवस्थैवेयं भवति। तृतीयपटलारम्भः इत्यनेन मूलगतात् शब्दोऽपि दर्शितः वस्यैवार्थान्तरम् आह अथ शब्दो हेत्वर्थः इति। ये प्रथमे ये पटल संगति किं वर्तते? प्रथमे पटले वर्ण निष्पत्ति प्रकार यद्यपि यूयम अक्षर संभूता सर्वान् नित्यम उवाचः। ये प्रथमे पटले ब्रह्मा विष्णु रुद्र और एतेषां सर्वेश्वरः एतेषां यूयम अक्षर संभूताः इति भगवतः वचनं वर्तते। यूयम अक्षर संभूता सर्वान् नित्यं सर्वान् इत्थम् उवाचः। प्रकृते पुरुषश्चैव इति वागर्थरूपतया प्रकृतस्य अक्षरस्य उक्त सर्वात्मता उपपत्तये ततः साधकादि शरीरान्तरार्थम् अर्थान् शरीरस्य साधकस्य शरीरे अन्तः अर्थ अंश उत्पत्तिः तत्र शब्दांशः तु न्यासादिभिः क्रियते और अंशस्य उत्पत्तिः तदभिव्यङ्ग्य मात्रकावर्णान्ता शब्दांशोत्पत्तिः अभिहिता किन्तु तत्र अर्थांश व्याप्ति तत्वानां विश्वव्यापितया अविधानेन उक्ता एव। तत्र शब्दांश व्याप्तिः तु इदानीं वक्तव्यम्। शब्दांशस्य अर्थांशस्य व्याप्तिः पुरा प्रोक्तम्, अर्थांशस्य व्याप्तिः इदानीं वक्तव्या इति एवम् अविधानम् इति भवति। पटलसङ्गतिः द्वितीयपटले यत् प्रतिपादितं तस्य अत्र विस्तरः वर्तते। तद्विभूति कथनाय तेषां निष्पन्नानां वर्णानां विभूतिः किम्? अग्निः सोमादिरूपेण व्याप्तिः। तत्र आदौ द्विप्रकारस्यो अग्नि सोमभेदतः वर्ण निष्पत्ति प्रकारम् अभिधाय तद्विभूति कथनाय तृतीयपटलारम्भः अथ शब्दः हेत्वर्थः। तत्र अथ शब्दो हेत्वर्थ इति गतपटलान्ते देवी तदात्मनिवेशित दिव्यभाव इति यदुक्तम्
तदेव अमुं हेतुं दर्शयति यस्मादिति। प्रथमपटलस्य सर्वान्ते किम् उक्तमासीत्? तत्र एकः श्लोकः आसीत्, शिखरणीचं पञ्चाशदंश गुणिता अथ यदा भवेत् सा देवी तदा विनिवेशित दिव्य भावा सौषुम्ण सुशिरो दरनाद संगात पंचाशदीरयति पंक्तिश एव वर्णान्। तो अस्मिन् श्लोके संपूर्णस्य द्वितीय पटलस्य संग्रहः जातः। देवी तदात्म विनिवेशित दिव्य भाव इत्यनेन तदेव अमुं हेतुं दर्शयति यस्मात्। यस्मात् कारणात् वर्णेषु तदीय परम कारणस्य अग्निशोमतया तदनुगमात् तेषां तदात्मकत्वम् इति भावः। वर्णानां ननु ननु प्राप्तचिदानन्दरूप पुरुष भावे भाव इति अत्र आनन्दग्रहणं किमर्थम्? प्राप्तचिदानंद पुरुष भावः इति अत्र आनन्दग्रहणं किमर्थं भवति? उच्यते आनंद उच्यते चिदानन्दौ एव अग्निशोमौ भवतः शक्तेषु तन्मात्रत्वम् एव न सोमरूपत्वम् इति मतान्तर प्रतिपादनार्थम् एव। अत्र ये आनंद चिदानन्दौ एव अग्निशोमौ चिद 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 भवति अग्नि चिदग्निः चिदग्निकुण्ड सम्भूता ललिता सहस्रनामसु आगच्छति। चिदानन्दौ आनन्दः भवति सोमः चन्द्रमा। भवतः शक्तिस्तु तन्मात्रत्वमेव न सोमरूपत्वम्। शक्तिः सोमरूपत्वं न भवति। शक्तिस्तु तन्मात्रमेव न सोमरूपत्वम् इति तत्र मतान्तर प्रतिपादनार्थम् एतत्। यद्तु शक्तीनां स्वरवर्णानाम् और कादीनाम् अग्निशोम इति पृथक् विभागः अपि वर्तते, तथापि मतान्तर प्रतिपादनार्थं तृतीयः एकस्तु द्विरूपः वर्तते अथ उभयात्मका वर्णाः अग्निशोम भेदतः त एव स्युत्रिधा भूता वर्णा एव मतान्तरे अग्नि सोमात्मका वर्णाः इति एकः संप्रदायः। अपरः मतान्तरं वर्तते त्रिधा त्रिविधम अग्नि इन और सोमात्मकः। इनो नाम सूर्यः। अमृत दीदिति ग्रहणम अमृत स्पारता अवबोधनार्थम। अमृत दीदिति नाम अमृतस्य स्पारता अमृतस्य स्वरादिषु अमृतस्य स्पारः भवति। तेन इदमपि सूचितम् प्रकृतकुण्डलिन्याः स्वरूप चिदग्नौ अपरिमित अमृततया तादात्म्यपर्यन्ततया विनियोगं प्रणवेन शक्त्या वा शान्तान्त उच्चारणेन विधाय ततो मातृकारूपेण मंत्रान्तररूपेण वा उदयः समुचितगुणनतो विभावनीयः। तो सोमे अमृतदीधिति ग्रहण अमृतस्य स्रावः भवति तवाद सुधाधारासारैः चरणयुगलान्तर विगलतीः प्रपञ्चं सिञ्चन्ति। तो तत्र अमृतदीधिति ग्रहणम् अमृतस्फारता अवबोध। स्फारः भवति अमृतस्य स्फारः अमृतस्य विस्तरः अनन्त्यम्। अमृते यत् तत्र द्वादशान्ते भवति षोडशी सप्तदशी कलाः तस्मिन् भवति अमृतस्य अत्यधिकं सर्वाधिकं स्फारः। तेन इदम् अपि सूचितं प्रकृतिकुण्डलिन्याः स्वरूप चिदग्नौ अपरिमित अमृततया तादात्म्यपर्यन्ततया विनियोगं तत्र तादात्म्यपर्यन्ततया विनियोगं प्रणवेन शक्त्या वा शान्तान्त उच्चारणेन। शान्तिः अत्र शान्तान्त उच्चारणः शान्तिः भवति। शान्तिकला निवृत्ति प्रतिष्ठा और विद्या निवृत्ति प्रतिष्ठा विद्या शांति शांत्यातीत शान्तान्त उच्चारणेन यदवा अकार उकार मकार इससे शांत कला भवति तस्य उच्चारणेन विधाय
ततो मातृकारूपेण मन्त्रान्तररूपेण वा उदयः समुचितगुणनतो विभावनीयः। तो एकः पक्षः अग्निशोमभेदतः द्विप्रकारः, तृतीयः पक्षः अग्नि इन सोमभेदतः। सूर्य अग्निचंद्र पाठक्रमात् अर्धक्रमः बलीयान् भवति इति न्यायेन एषां द्वितीय श्लोकार्धस्य अर्थः एवं भविष्यति। सोमेन अग्निविभागतः, सोम इन अग्निविभागतः, अग्नि इन सोम विभागतः। अग्नि सूर्य और चंद्र विभागतः। ये त्रिगुणात्मक त्रिगुणत पक्ष वर्ण तदर्थानाम अग्निशोमा अभेदाभिप्रायेण उक्तं कथमिह विभाग इत्यत्राह सर्ववर्णेषु स्वरेषु आरंभे व्यंजनेषु अवसाने चाति सूक्ष्मत्वेन आकारस्य संज्ञा सद्भावाद अंशद्वयोपपत्तिः। स्वरेषु आरंभे अकारे, व्यंजनेषु अवसाने मकारः, अतिसूक्ष्मत्वेन आकारस्य सद्भावाद अंशद्वयोपपत्तिः। अकारः अकारस्य कारणावस्थाया अन्या नित्यादि कारणावस्थायाः प्रकृत पुरुष प्रकृति ग्रहणम अग्निशोमयोः स्वरूपभेद प्रतिपादनार्थम नात्र प्रकृति पुरुष मात्रतया सोमाग्नि आत्मकत्वम किंतु भोक्तृभोग्य रूपेण। अत्र प्रकृति पुरुष मात्रतया एव सोम अग्नियात्मकत्वम न भवति, किंतु भोक्तृभोग्य रूपेण तदभिव्यक्त्यर्थमपि चिदग्न्यमृतदीधिति पदोपादानम्। चिदग्न्यमृतदीधिति समविभागतो वा इति प्रायिकम् एतत् तठान्ततया सोमांशस्य विभागात्। यद वक्ष्यति आदिठान्तम् आदिठान्त अकारम् आरभ्य ठकार पर्यन्तम् तत्र अकार तो एवं अयु ए औ पुरुषांशः दीर्घपंचकः आ इ उ ए औ स्त्री अंशकः री री लिरिलि नपुंसकांशकः एवं बिंदु विसर्ग स्त्री पुरुषादीनाम् अनुगामिनः भवन्ति। एवं वर्णानाम् अत्र और सूर्य चंद्र अग्नि इत्येभ्यः अत्र समन्वयः क्रियते अस्मिन् पटले। तो एतावता आदिठान्त मुक्ता आदिठान्त आदि ही ये विशुद्धि चक्रे अकारादि अकारम अकारः और वह्नि तत्र वह्नि अनाहत चक्रे कादिठान्त तत्र ठकारः अन्तिमः वर्णः। एवं आदिठान्त मुक्ता यद वक्ष्यति आदिठान्त मुक्ता गूढ़मर्थं दर्शयति यस्य रहस्यार्थं किम् अनेन च इत्यादिना प्रपञ्चयागादिषु इति प्राणाग्निहोत्र ग्रहणम्। तो प्रपञ्चयागः किं भवति? एषिषरार्हस्वदीर्घभेदेन द्विविधा मता पूर्वोर्हस्व परो दीर्घो बिन्दुसर्गान्तिकौ च यौ स्वराणामेव पृथग्व्याप्तिं दर्शयन् तेषाम् अष्टमूर्ति तत्शक्त्यादिवाचकत्वाय द्विप्रकारम् आह एषु इति। तो एष्वेव स्वराः प्रपञ्चयागादिषु अस्य गूढ़मर्थम् अतः अस्य उपयोगिता को वर्तते प्रपञ्चयागे प्राणाग्निहोत्र ग्रहणम्। प्राणाग्निहोत्रे निवेद्य विधो देव निवेद्य दिवे निवेद्ययोरन्तराग्नि इन्दुभावना अपि गृह्यते। इदानीं प्राणाग्निहोत्रे नैवेद्यं निवेद्यते। प्राणाग्निहोत्रम् अस्माभिरधीतम् अग्रे च वक्ष्यति। तत्र देव निवेद्ययोः अन्तर अग्नीन्दुभावना अपि गृह्यते। तारशक्त्यादिपूर्वकम् इति मूलमन्त्रादिग्रहणम्। नमः स्वः स्वाहा इति वा मूलमन्त्रादिग्रहणं, यद्वा नमः स्वः स्वाहा इति वा ग्रहणं भवति। तावेव
तावत्येव अंशे अयं विकल्प इति ज्ञेयम् इतरो अवशिष्ट तारशक्त्यादिपूर्वकं दादिक्षान्तम् उक्त्वा ठकार पर्यन्तं दादिक्षान्तम् उक्त्वा अग्नये नमः स्वाहा इति वा अग्निमन्त्रः। प्राणाग्निहोत्रे तु उन्मीलितवर्णाः वैलोम्येन स्युः इति बोधव्यम्। सोमेन अग्निविभागत इत्यत्र इनः सूर्यः एकः पक्षः सोम और अग्नि सोम पक्षः प्रथमः, द्वितीयः सोमेन अग्निविभागत इत्यत्र सोम इन अग्निविभागतः, अत्र सोमेन तत्र न भवति, सोमेन अग्निविभागतः इत्यत्र इनः सूर्यः मिश्रं रूपम् इति। प्रकृतिपुरुषयोर्वर्णेषु अकार तदितरांशयोरपि भावः। तत्र प्रकृतिपुरुषयोः वर्णेषु अकारः पुरुषः और अन्येषां शक्तिः इति इत्यविभागः अत्र सूच्यते। प्रकाश्य अंशाभ्यां वा इत्यत्रापि समानमेतत्। प्रकृतिपुरुषः अत्र न निषिध्यते। प्रपञ्चसारक्रमे प्रकृतिपुरुषयोः निषेधः न कृतं, किन्तु अपीति समुचितम्। मतान्तरे प्रकृतिपुरुषयोर्वर्णेषु अकार तदितर अंशयोः अपि ग्रहणं स्यात्। प्रकाशांशाभ्यां वा इत्यत्रापि समानमेतत्। तो प्रकृतिपुरुषयोः वा ग्रहणं स्यात्, मतान्तरे प्रकाश्याभ्यां वा ग्रहणं स्यात्। कलात्मा वा इह सूर्यो अभिप्रेयते। तत् सूर्यः भवति द्वादश कलात्मा, द्वादश कलात्मा सूर्य एव अत्र अभिप्रेयते। स्वर इति सूर्य इति पदेन द्वादशानां स्वरस्पर्शव्यापक भेदेन वा इत्यनेन उत्तरश्लोकस्य मुख्यार्थो विदर्शितः। अत्र त्रिधा स्थितयः सम्प्राप्ता। एकस्तु प्रकृतिपुरुषयोः अत्र संगतिः, प्रकाशांशाभ्यां संगतिः, और कालात्मा वा यह सूर्यो अभिप्रेयते। कालात्मा कालस्य प्रेरकत्वात् सूर्यस्य, सूर्य एव कालात्मा इति अत्र सूर्यः अभिप्रेयते स्पर्श व्यापक भेदेन। स्वरेषु आदि षोडश स्वरेषु कादि और मान्तेषु स्पर्श व्यापक भेदेन, मकारान्तेषु स्पर्श व्यापक भेदेन वा इति अनेन उत्तरश्लोकस्य मुख्यार्थो विदर्शितः। उत्तरश्लोकः किम्? आद्यन्तस्वरषड्गस्य मध्यमं यच्चतुष्टयं वर्णानाम् आगम धनैः तन्नपुंसकमीरितम्। अस्य अग्रिमः श्लोकः विवर्तते नपुंसकस्वराणां स्वरगणानां अयनस्थिति कथनम्। तो अत्र आगम अनेन च इति पूर्वद्वया पूर्ववद् पूर्ववद् व्याख्येयम्। शोषणादिविधानात् नाभ्यादिषु सूर्यादिमण्डल भावनायाम् अपि एषाम् उपयोगः। तत्र शोषणादिविधानं किम्? आदौ शोषणं भवति, यम तत्र संकोच शरीरस्य शोषणं भवति, तदनन्तरं तस्य दाहः भवति, तदनन्तरं तस्य आप्लावनम् आप्यायनं भवति, तदनन्तरं भवति सकलीकरणम्। तो सकलीकरणपर्यन्तं शोषणादिविधानात् नाभ्यादिषु, नाभौ तत्र सम्पूर्णस्य प्रपञ्चस्य शोषणं क्रियते। सूर्यादिमण्डलभावनायाम् अपि एषाम् उपयोगः। तत्र वर्णानां सोम सूर्य अग्न्यात्मकत्वं, प्रकृतिपुरुषात्मकत्वं, प्रकाशांशात्मकत्वं और स्वरस्पर्श व्यापकत्वं, तत् अस्य सर्वस्य अंतर्यागे यद्वा प्रपञ्चयागे उपयोगिता वर्तते। स्वराख्या षोडशे इत्यत्र सूक्ष्ममर्थमाः 38 कलान्यासः। ये अग्रे पठ्यताम्। द्वितीय श्लोकः पठ्यताम्। सोम सूर्याग्नि कलानाम एतद्ग्रहणं मण्डलमन्त्रा इति व्यापकमन्त्राः ते च कृष्णतया पठिता प्राणपटिष्ठा मन्त्रकृत्यस्तु
दीक्षायाम् एव वक्ष्यते ननु कश्चिदंशः इह सूचितः क्व पुनरंशान्तरम् इति तदाह असूचितम् इति उत्तरत्र इति तत् कलाकथने किञ्चिद् इति सम्प्रदाय लभ्यो अवशेष इति भावः। द्वितीये यत् स्वराणाम् एव प्रतिव्याप्तित्वं पृथग्व्यापितं व्याप्तिं दर्शयन् तेषाम् अष्टमूर्ति तत्शक्त्यादिक वाचकत्वं द्विप्रकारत्वम् अपि आह। और द्विप्रकारत्वं स्वराः ह्रस्वादिभेदेन द्विधा तत्र अ इ उ ये तेषां किं भवति पुंरूपम् अ इ उ इत्यादीनां पुंरूपं भवति और दीर्घानां ए ऐ ओ औ एतेषां स्त्रीरूपं अ इ उ एतेषां ह्रस्वानां ह्रस्वानां पुंरूपं दीर्घानां स्त्रीरूपम और रीरी और लिरी इतयोः नपुंसकरूपत्वम्। अस्य व्याख्यानं क्रियते स्वराख्या षोडश इति सूक्ष्ममर्थमाह 38 कलान्यास। अस्य 38 कलान्यासे उपयोगिता वर्तते। अच्छा जी, मंडल मंत्रा अपि व्यापक मंत्रा ये चेह कृष्णतया पठिता। मंडल मंत्रापि मंडलानां ये सूर्यमंडलस्य 12 अग्निमंडलस्य 10 कलानां 16 मंडल मंत्रापि व्यापक मंत्राः अत्र यतो हि कंभं गंपं गंपम इत्यादीनां मंडलानाम् अत्र उल्लेखः नास्ति। षण्डवर्णान् निस्सार्य मंडल मंत्रापि व्यापक मंत्राः ये चेह कृष्णतया पठिता प्राणप्रतिष्ठा मंत्र कृप्तिस्तु दीक्षायामेव वक्ष्यते। ये प्राणप्रतिष्ठा मंत्रः तत्र भवति ये तत्र प्राणप्रतिष्ठा मंत्रः किं भवति आं ह्रीं क्रों यं रं लं वं शं सं सं मम प्राणा यः प्राण मम जीवा यः स्थितः तत्र यं रं लं वं शं शं सं तत्र येषां ऊष्माणः और स्पर्शाः येषां प्रतिष्ठा मंत्र कृप्तिः दीक्षायाम् एव वक्ष्यते। ननु दीक्षा प्रसंगे अग्रे वक्ष्यति ननु कश्चिदंशय्य सूचितः क्व पुनरंशान्तरम् इत्याह असूचितम् इति। तत् कथं न सूचितम् अग्रे वक्ष्यमाण दीक्षा प्रसंगे तस्य सूचना तस्य उल्लेखः भविष्यति। उत्तरत्र इति तत्तत् कलाकथने किंचिदिति संप्रदाय लभ्यो अवशेष इति भाव। येषु स्वरा इत्यत्र मुख्यार्थम् अर्थान्तरञ्च दर्शयति। स्वराणामेव अत्रेषु इति एतेषु वर्णेषु मध्य इत्यर्थः। इत्येषु वर्णेषु मध्य इत्यर्थः। मध्य ह्रस्वदीर्घ शब्दाभ्यां मूर्तिशक्त्यात्मक पुंस्त्री द्योतकाकार ग्रहणम्। ह्रस्वमन्त्राः अ इ उ इत्यादयः ए ओ इत्यादयः भवन्ति पुंरूपाः और दीर्घमन्त्राः आ इ उ और ऐ औ अम् इत्यस्य अपि अस्मिन्नेव अन्तर्भावः। ते भवन्ति पुंरूपाः और स्त्रीद्योतकाः अन्ये भवन्ति तथा च मूर्तिशक्तिरूपेण व्याप्तिरियं मुक्ता भवति वाच्यवाचकयोरभेदात्। मूर्तिरूपेण ह्यः अपि अस्य प्रसङ्गात् तेषाम् अष्टमूर्तितः तत्शक्त्यादिकवाचकत्वा अवयवित्यनेन च एतावत् लभ्यत। अष्टमूर्तीनां भवः शरवः रुद्रः येषां मूर्तीनां शक्तयः सन्ति। शैवे भवादयो अष्टौ मूर्तयो वामदेवादयश्च शक्तयः। यस्मिन् नव भवन्ति। वामदेव मंत्रे कति सन्ति? वामदेवाय नमो, ज्येष्ठाय नमः, कालाय नमः, कलविकरणाय नमः, बलाय नमः, बलविकरणाय नमः, बलप्रवधनाय नमः, सर्वभूतधनवाय नमः, मनोन्मनाय नमः। तो मन्यत्र कश्चित् अन्तर्भावतिरोभावाभ्यां वामदेव इति मंत्रे अष्टशक्तयः सन्ति। नो चेत् भवादिभ्यः
येषां संगतिर्न भवति। वैष्णवे विष्णुआदिमूर्तयः, वैष्णवे विष्णुआदिमूर्तयः आदिशब्देन अष्टप्रकृत्यादिग्रहणम्। मिथुनानामेव इह इति वाच्यता उपपत्तिः। वाच्यत्वं भवति वामदेवादि अष्टमूर्तीनाम् अष्टवर्गाणाम् और वैष्णवे विष्णुआदिमूर्तीनाम् और एवं आदिशब्देन अष्टप्रकृत्यादिग्रहणम्। मिथुनानामेव इह वाच्यतोपत्ति मूले पूर्वो ह्रस्व इत्यादिना तद्विभागो उक्तः अपि उक्तः स्वराणां द्वये द्वये पूर्वः पूर्वो ह्रस्वः परः परो दीर्घः इत्यर्थः। बिन्दुसर्गान्तिकी च तावतिति ह्रस्वानाम् अन्ततो अनुस्वारो दीर्घाणां विसर्जनीयः। तथा च वक्ष्यति दक्षसव्यस्थितह्रस्वदीर्घाः किं पञ्चोदय किं भवति दीर्घाः पंचोदयन पंचोदयन्ति दीर्घा ह्रस्वदीर्घा पंच उदयन्ति चेत् इति तद्विषयम् एतत् बिन्दुविसर्गौ तत्र एतान् आहत्य किं नाम विसर्जनीयान् आहत्य विसर्जनीयानां ग्रहणे सति पञ्चानाम् उदयः विसर्जनीयानाम् अकुह विसर्जनीय अकुहानां तद्विषयमेतत् बिन्दुविसर्गौ ह्रस्वदीर्घाणाम् अन्ततः संयुज्यते इति वक्ष्यति च बिन्दुविसर्गौ पुरुषाद्यनुगतौ इति। स्पष्टं भवति न वा? अष्टमूर्ति तत्शक्त्यादिवाचकत्वा दिप्रकारकल्पत्वम् ऐषु आद्यनंत स्वर षटकस्य मध्यमं यच्चतुष्टयं वर्णानाम् आगमधनैः तन्नपुंसकमीरितम्। आगमधनैः आगमैव जैसे यथा यद्वैष्णवानां धनम् इति श्रीमद्भागवत विषये कथ्यते तथैव ये आगमिकाः आगमेषु कृतभूरिपरिश्रमाः सन्ति तेभ्य एव एवं भाव्यते यत् रि इति चतुष्टयस्य नपुंसक इति संज्ञा भवति। आद्यन्तस्वरषट्कस्य श्लोकेन व्याप्त्यन्तरम् उच्यते तदाह स्वराणाम् इत्यादि तद्वर्णानां मध्ये नपुंसकमीरितम् इति अद्वैत न अत्र एतदर्थसिद्धम् इति दर्शयति अवशिष्टह्रस्वपञ्चकस्य। एतावता सर्वं व्याख्यातं किमवशिष्टं ह्रस्वपञ्चकम् अ इ उ और ए ऐ ए ओ एतेषां भवति ह्रस्वदीर्घाणां पुंस्त्रीद्योतकाकारतया इत्थं विभागा सिद्धिः इति भावः। इत्थं विभागसिद्धिः तो स्वरेषु षट्कस्य स्त्रीरूपत्वम् अन्येषां पुंरूपत्वम् और रीत्यनयोर् नपुंसकरूपत्वम्। ननु आद्यन्त स्वरषड्कस्य इत्थं विभागाविधानं किमर्थम् अस्य किं प्रयोजनम्? स्वरेषु तत्र आगमिकेऽपि एवं ऊह्यते अकार हकार अकार स्वराणां शिवात्मकत्वं मन्यते अकारस्य। ककारम् आरभ्य भवति शक्ति सदाशिव ईश्वर शुद्ध विद्या इत्यादि क्रमः प्रसरः। शक्ति शिवशक्ति सदाशिव ईश्वर इति अकारः शिवः मन्यते किन्तु अत्र अकारेषु एव शिवशक्ति तत्र स्त्री पुं नपुंसकत्व विभागस्य किं प्रयोजनम्? केवलं पूर्वषट्कं व्यञ्जनगर्भ मध्यम चतुष्कं तत् समवेतयोरेव फलकारयोः व्यञ्जनमात्रतया एव अभिप्रेतवान् केवल स्वर संयोग रूपम उत्तर चतुष्कम स्वर व्यंजन पक्षयोः समौ बिंदु विसर्गौ स्वर कार्याणि व्यंजनानि व्यंजन संयोग रूपस्य क्षकारः तस्य सकल संयोग प्रदर्शनार्थत्वात् इत्येतत् प्रदर्शनार्थम् इत्थं विभागाविधानम्। विभागः किमर्थं कृतं? केवलं पूर्वषट्कं व्यंजनगर्भ मध्यम चतुष्कम्
व्यञ्जने व्यञ्जनेषु गर्भं मध्यमचतुष्कं तत्समवेतयोरेव फलाकारयोर्व्यञ्जनमात्रतया एव अभिप्रेतत्वात्। व्यञ्जनगर्भे ये तत्र व्यञ्जनादिषु ये किं भवति, ये अकार, ये लकारादिषु अकार उच्चारणार्थं भवति न वा? तो केवलं पूर्वषट्कं अ ये उ आ ये उ आ तत् पूर्वषट्कं व्यञ्जनगर्भमध्यमचतुष्कं तत्समवेतयोः रेव फलाकारयोर्व्यञ्जनमात्रतया एव अभिप्रेतत्वात्। केवल स्वर संयोग रूपम उत्तर चतुष्कम स्वर व्यंजन पक्षयोः समौ बिंदु विसर्गो स्वर कार्याणि व्यंजनानि व्यंजन संयोग रूपम। तत्र प्रथम चतुष्कम केवलम मध्यम चतुष्कम व्यंजन गर्भम गर्भम गर्भ मध्यम चतुष्कम फलाकारयोः व्यंजन मात्रतया एव तस्य व्यंजनम् एव तावत् अभिप्रायः भवति। केवल स्वर संयोग रूपम उत्तर चतुष्कम स्वर व्यंजन पक्षयोः समौ बिंदु विसर्गौ स्वर कार्याणि व्यंजनानि व्यंजन संयोग रूपश्च चकारस्तस्य सकल संयोग प्रदर्शनार्थत्वात्। सकल केवल स्वर संयोग रूपम उत्तरत्र स्वर व्यंजन व्यंजन पक्षयोः समौ बिंदु विसर्गौ स्वर कार्याणि व्यंजनानि व्यंजन संयोग रूपश्च क्षकारः स्वर व्यंजन संयोग रूपः ककार शकारयोः संयोग रूप क्षकारः तस्य सकल सकल संयोग प्रदर्शनार्थत्वात् इत्येतद् प्रदर्शनार्थम् इत्थं विभागाविधानम्। अस्य विभागस्य अविधानं त्रेधा विभागाः स्वरेषु यत् कल्प्यते तस्य अयमेव अभिप्रायः। बिंदु विसर्गौ इति पुंस्त्री नपुंसकानाम् अंतर्मुखतया बिंदु अनुगतो बहिर्मुखतया विसर्गानुगमः। तत्र बिंदुः भवति अंतर्मुखतया, तत्र विसर्गस्य विसर्ग एव बहिर्मुख विसर्गान् बहिर्मुखतया विसर्गः अंतर्मुखतया विन्दति। यतोहि नादश्रवणेन जना अंतर्मुखिनः भवन्ति और बिंदु विसर्गः सृष्टिक्रमम् अनुसृत्य बहिर्मुखतया विसर्गानुगमः। अत इह स्वराणां स्त्रीपुंस नपुंसक व्याप्तौ देवी तथा तदात्म विनिवेशित दिव्य भावे इत्यसौ हेतुः। स्त्री नपुंसकयोः यद् देवी स्त्री नपुंसक अर्थात ह्रस्व दीर्घ और षण्ढ लिरि इत्यत्र देवी तदात्म निवेशित दिव्य भावे इत्यसौ हेतुः। यथा पूर्वश्लोकः मनसि द्वितीय पटलस्य विनिवेशिता देवी तदात्म विनिवेशित दिव्य भावा। ये देवी तदात्म विनिवेशित दिव्य भाव देवी नाम वागैव देवी इति पदे निर्दिश्यते इति आगमिकैः प्रपञ्चहरतन्त्रे विस्वीकृतम्। यथा महेश्वराभिनवगुप्तः मन्ये पश्चाद्भूतः महेश्वराभिनवगुप्तेन अपि एतेषां मतं स्वीकृतं यत् परा एव वाग् देवी इति पदेन निर्दिष्टा। अत्र तु देवी इति पदेन देवी नाम सौषुम्ण वर्धम सुशिरोदरनाद संभात पंचाशदीरयति पंक्ति स एव वर्णन देवी तदात्म विनिवेशित दिव्य भाव। यदानीं पंचाशद अंशगुणिता देवी भवति तदानीं सा आत्मविनिवेशित दिव्य भावा भवति। दिव्य सा देवी यदानीं किंचित परिच्छिन्नाः कश्चित् वर्णादिषु अवष्टब्धा भवति यदा तदानीं देवी भवति अवरप्रमात्र हेतु किंचित कत्व संकोचः देव्याम् आगच्छति। इदानीम् अशेष पंचाशद वर्णानाम् आदिमान्त्य परमशिवस्य विमर्शरूपिणी देवी तदानीमेव भवति यदानीं पंचाशद वर्णानां वर्णानि आत्मनि तदात्म विनिवेशित दिव्य भावाः इत्यस्य अर्थः दिव्य भावः भवति आत्मविनिवेशित दिव्य भाव अर्थात अहमर्थ पर्यवसायिनी भवति। एक अत्र श्लोकः वर्तते मंगलाचरण श्लोकं संक्षेप शारीरकस्य वक्तारमासाद्य यमेव पूर्वं
सरस्वती स्वार्थ समन्विता बहुत। ये अस्मिन् बहु ये अर्थगर्भिता उक्तिः वर्तते, अर्थगर्भा उक्तिः वर्तते। वक्तारमासाद्य यमेव पूर्णं सरस्वती स्वार्थ समन्विता भूत निरस्त दुस्तर्क कलंक पंकाम किम नमामि। अंगरमर्जितांग। तो तत्र सरस्वती स्वार्थ समन्विता भूत स्वार्थः भवति अहमर्थः आत्मनो अर्थः। तो यस्य यम वक्तारम् आसाद्य सरस्वती स्वार्थ समन्विता अर्थात अहमर्थ प्रतिपादयिदिरी अभवत् सरस्वाभूत सा भवति अर्चितांघ्रे शंकर। अत्र अर्थांतरो हे शिवः एव स्वयं स्वविमर्श शक्त्या स्वविमर्श शक्ति शबलितः सन् तस्यां संपूर्णं समाविश्यते। तर्हि एव अत्रापि प्रोक्तं देवी तदात्म विनिवेशित दिव्य भावे इत्यसौ हेतु। दिव्यः देवः महादेव एव तस्य भावः तस्य विमर्शः अहम अहम विमर्शः तत् अहमर्थ विमर्शात्मिका देवी भवति इत्यत्र हेतुः। अपि तु अन्य एव इति प्रतिपादनार्थम् इहागमधनैः ईरितम् आगमधनैः इति अयमर्थः। आगमे आढ्याः आगम वित्तम आगम शास्त्रे ये पारंगता ते आगम धनिनः। अपितु अन्य ये वेति प्रतिपादनार्थम इह आगम धनैः ईरितम उक्तम इति एतत् अभिप्रायेण विवृणोति आगम प्रधानैः अयमर्थः। अतः शिवादितत्वावस्थाः तावदमी वर्णाः वर्णानाम् इदानीं शाब्दी सृष्टिः आर्थी सृष्ट्या कथं समन्वयति इत्यत्र अग्रिमे भागे प्रतिपादितं। शिवादितत्वावस्था तावदमी वर्णाः शिवः आदिः येषां तत्त्वानां तत्र अवस्थानम् एव येषां ते अमी वर्णाः तदुक्तं प्राक् सा तत्त्वसंज्ञा इत्यत्र इत्यादि। तस्मात् न किंचिद उत्तरं तदनुत्तरम् अनन्तत्वं शिव एव। तो यद्यपि अत्र ते आगमिकेषु तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी ये त्रिप्रकाराः भगवत्याः तत्त्वेन अन्वयः प्रतिपाद्यते। तत्त्वाधिका तत्त्वमयी तत्त्वाधिका विश्वोत्तीर्ण षट्त्रिंशत् तत्त्वातीता तत्त्वात्मिका। अस्मिन् पक्षे यतो हि प्रपञ्चसारकारेण पञ्चविंशतिः तत्त्वानि स्वीकृतानि। तत्र ललिता किं नाम अखण्ड अस्मिन् पुराणे ब्रह्माण्डपुराणे ललितोपाख्याने अपि पञ्चविंशतिः तत्त्वानि स्वीकृतानि सन्ति। तो मन्ये विशिष्टाधिकारसम्पन्नानां कृते एव षट्त्रिंशत् तत्त्वानि भवन्ति। अन्येषां लौकिकानां साधारणानां कृते पञ्चविंशतिः एव तत्त्वानि सन्ति। एतेषां तत्त्वानां तत्त्वसंज्ञा किञ्चित् उत्तरम् अनुत्तरम् एभ्यः परतरं किमपि नास्ति। तो तत् और यस्मात् परतरं किञ्चित् नास्ति तद्भवति शिव एव। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। तो तद्भवति तत्त्वोत्तीर्णं तत्त्वाधिता। आधिक्यं नाम तत्र तत्त्वात्मकत्वे सति एव आधिक्यं भवति सर्वथा उत्तीर्णा वा अधिका भवन्ति। एकस्तु भवति स भूमिं सर्वतो वृत्वा अत्यतिष्ठत् दशाङ्गुलम्। तो तत्र भूम्यादीन् सम्पूर्णं प्रपञ्चं व्याप्य प्रपञ्चोत्तीर्णत्वेन अत्यतिष्ठत् दशाङ्गुलं। प्रपञ्चोत्तीर्णश्च वर्तते प्रपञ्चावच्छिन्नश्च वर्तते। एकस्तु ईदृशा ऊहा भवति। द्वितीयः भवति प्रपञ्चे प्रपञ्चोत्तीर्णं प्रपञ्चं न व्याप्नोति किन्तु प्रपञ्चं अस्पृशन्नेव प्रपञ्चोत्तीर्णः। यथा भवति ये तत्र अध्यासवादे तत्र अध्यासेन तादात्म्य और सादृश्यं तादात्म्यं तत्सर्वम् अत्र निराक्रियते।
तो प्रपंच अनवच्छिन्नः प्रपंचमयः प्रपंचोत्तीर्णः उत्तीर्ण इत्यस्य अर्थः मन्ये अतीत इति वा इत्यस्मिन् अर्थे उत्तीर्णः मन्यते। तत्वाधिका तत्वमयी तत्वमर्थस्वरूपिणी वो तत्वमात्र पंचविंशति तत्व परिमिता वा तत्वमर्थस्वरूपिणी तत्वाधिका तत्वम् अतीत्य स्थिताः अर्थात् शैवागमिकेषु अपि अध्वातीतो भवेत् शिवः इति षडध्वानां षडध्वातीतः शिवः भवति षडध्वावच्छिन्नः न। केषाञ्चित् कौलिकानां यद्वा केषाञ्चित् सव्यापसव्य मार्गवतां मते तु प्रपंच तत्र अध्वव्याप्तः अध्वानि व्यापनोति अध्वातीतश्च भवति और किन्तु सिद्धान्ततः अध्वातीत एव। अत्र तत्त्वाधिका इति उक्ते तत्त्वातीता इति अर्थः समीचीनं प्रतीयते। तो तत्वसंज्ञा इति अत्र इत्यादि अस्मात् न किंचित् उत्तरम्। तदनुत्तरम् उत्तरमन्तत्वम् तन् अनुत्तरमन्तत्वम् अनुत्तरमत्तत्वं वा तदनुत्तरमन्तत्वम्। ये मन्तत्वम् इत्यस्य विच्छेदः कथं स्यात् सर्वमभाग प्रस्थाप्यते। तदनु तद् अनुत्तरमन्तत्वम् इव एव। अनुत्तरम् यस्मात् किञ्चित् उत्तरं अनुत्तरमन्तत्वम् तत्त्वसंज्ञा यस्मात् न किञ्चित् उत्तरम् यस्मात् उत्तरं नास्ति अनुत्तरम् अस्ति यदुत्तरं किमपि अन्तो नास्ति यदुत्तरः अनुत्तरमन्तः। अच्छा अनुत्तरमन्तत्वम् ये अनुत्तरमन्तत्वम् तत्र अनुत्तरमन्तत्वं भवति शिव एव। एवम् अत्र तरप्तमपौ भवति घः इति तरप्तमपौ घः तरप् अनुत्तरं कतर कतमः जाति कथं कतमः तत्र अनुत्तरतमः इति भविष्यति। अनुत्तरमन्तत्वम् अस्य अशुद्धं प्रतीयते। तद् अनुत्तरतमत्वं शिव एव। द्वयोः मध्ये कः कतर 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 कतमः जाति परिप्रश्ने इति कतर कतरन्नो गरीयान् और अन्यः यदि एक एव भवति तद् अनुत्तरतमत्वम् इति अर्थ इति समीचीन इति पाठः सम्यक् प्रतीयते। अत्र कश्चित् अन्वये यद्वा मुद्रणे त्रुटिः आगता। अनुत्तरतमत्वम् अनुत्तरम् अन्तत्वमपि अनुत्तरम् अन्तत्वं यस्य अनुत्तरम् अन्तात् तस्य भावः अनुत्तरमन्तत्वम्। यद् यदपेक्षया किमपि तु नास्ति सर्वान्तो अनुत्तरमन्तत्वम्। अस्मिन् महेश्वर अभिनवगुप्तेन षोडशस्वरेषु अनुत्तर इत्यस्य षोडश अर्थाः कृताः। तेषु एकः तरप्तमः शुक्लतरः शुक्लतमः इत्यपि अर्थः तत्र वर्तते। शुक्लतमः शुक्लतरः तो यदि शिवः तर्हि तम अनुत्तरमन्तत्वं शिव एव। अच्छा अनुत्तरस्य भावः अनुत्तरमान् अनुत्तरमन्तत्वम् अनुत्तरमतः अनुत्तरमन्तः भावः अनुत्तरमन्तत्वं शिव एव। शिक्षोभनं ये भवता सुष्ठु पदच्छेदः कृतः। न अत्र अनाहत नात्र अनाहतानाहत न अत्र आहतानाहत भेदो विवक्षितः। अत्र अनाहताः न अत्र अनाहत आहत अनाहत भेदो विवक्षितः तस्य वाचकोऽयम् आकारः। तत्र आकारे आहत अनाहत भेदः अत्र न विवक्षितः। आकार इत्यत्र
अकारः मतान्तरे तत्र आहत अनाहत इति भेदः अकारेण भवति। तस्य वाचकोऽयम् अकारः तस्याविधायकत्वात् तदीयविमर्श विमर्शशक्तिमूर्तिरूपत्वात् तदा आगमधनपदेन एतदुक्तम्। शिवस्य विमर्शशक्तिरूपत्वात् आगमधनैः धनपदेन आगमधनैः एवमुक्तम् इति अत्र वदति। आगमधनैः मूले प्रपञ्चसारमूले वर्णानाम् आगमधनैः तन्नपुंसकमीरितम्। आचार्य अ इति सूत्रे विवृतम् अनुद्य समृतत्वं तत्र विधीयते अन्तिमे अष्टाध्यायी अ अ तो विवर्त भावस्य संवरणम् एव तत्र अव्यक्तरूपता आकारस्य वक्तुं शक्यते। मूलाधाराद आकार शिवात शक्ति इच्छादिपूर्वकम भोग्यार्थस्य ईषत् स्फुरत्तावा आनंदेच्छादि मेलन पूर्वकम विसर्गशक्त्यभिव्यक्त्यौ अभिव्यक्तौ आत्ममायादिक्रमेण भोग्यवस्तुनो घटपटादि आकारेण दर्शनदशापत्तिः। अत्र आगमधनैः आगमपदेन आगमधनपदेन किमुक्तम्? तस्या विधायकत्वात् तदीय विमर्शशक्तिमूर्तरूपत्वम्। मूलाधाराद आकार शिवात् शक्ति इच्छादिपूर्वकं भोग्यार्थस्य ईषत् स्फुरत्ता वा आनंदेच्छादि मेलन पूर्वकं ज्ञानेच्छा क्रिया ज्ञानेच्छा आनंद ज्ञानेच्छा आनंद इच्छादि मेलन पूर्वकं विसर्ग शक्ति अभिव्यक्तौ आत्ममायादिक्रमेण भोग्य वस्तुनो घटपटाधिकारेण दर्शन दशापत्तिः। पुनस्तत्रैव शिवे तत्शक्ति उत्क्रमेण प्रविलयः। पुनस्तत्रैव तत्र संहार दशायां शक्ति उत्क्रमेण प्रवलयः वाच्यवाचकयोरभेदाद् अनुत्तरं तत्त्वमेव अयम् अकारः। अकारः सर्ववर्णाद्य तत्र अकार इत्यस्य अनुत्तर इत्यपि संज्ञा भवति। अकारः स च पुंस्त्री नपुंसकेषु पुरुषः स्वानन्दशक्तिधर्मित्वात् स्वतन्त्रत्वात् च। यतो हि वाच्यवाचकयोरभेदानुत्तरं तत्त्वमेव अकारः स च पुंस्त्री नपुंसकेषु पुरुषः स्वानन्दशक्तिधर्मित्वात् स्वतन्त्रत्वात् च स्त्री पुंस्त्री नपुंसकेषु पुरुषः। किंच स एव इह पुरुषः अन्ये तु वर्णाः प्रकृतिरेव। अकार एव पुरुषः अन्ये वर्णाः प्रकृतिरेव। ततश्च अनुत्तर अकार एव पुरुषः तस्य चिद्रूपस्य आनन्दितुः आनन्द एव तद्धर्मत्वात् शक्तिः। यद् पुरुषः तस्य चिद्रूपस्य पुरुषस्य आनन्दितुः आनन्द एव तद्धर्मत्वात् शक्तिः। यद्यपि अस्य स्वरूपम् एव आनन्दचिदानन्दैकरसत्वात् तस्य किन्तु स आनन्द तद्धर्मत्वेन विकल्पनीयः। तो आनंद तद्धर्मत्वात् आनंदः शक्तिः इति तो पुरुष आनंद स्वरूप एव पुरुषस्य स्वरूपतः एव आनंद चिदानन्दैकरसत्वात् पुरुषः आनन्दमय एव आनन्दरूप एव। तर्हि तस्य शक्तेः धर्मत्वेन आनन्दः कथं कल्प्यते? किंतु स आनन्दधर्मत्वेन कल्पनीयः। यद्यपि अस्य स्वरूपमेव आनन्दचिदानन्दैकरसत्वात् तस्य किंतु स आनन्दः तद्धर्मत्वेन कल्पनीयः। तदुक्तं प्रकाशविमर्शरूपेण चिदानन्दरूपेण वा। तत् प्रकाश एव चित् और विमर्शः आनन्दरूपेण वा। यद्वा तस्य स्वातन्त्र्यमेव शक्तिः सा तत्स्वरूपविश्रान्ता। तस्य पुरुषस्य स्वातन्त्र्यशक्ति स्वातन्त्र्यम् एव इत्यत्र
बहु तत्र शास्त्रार्थः वर्तते शैवपरिभाषायाम् और शैवपरिभाषायाम् अपि अस्य परमेश्वरस्य एका एव शक्तिः आनन्दशक्तिः एव ज्ञानेच्छा क्रिया इति रूपेण प्रसरति। तो येषाम् अन्योन्यभेदः अपि नास्ति और इच्छाशक्तिरपि भेदः नास्ति। इच्छाशक्तिश्च पुनः परमेश्वरेण अभेदभाजा परमेश्वरेण अविनाभावभूता इच्छाशक्तिर्भवति। अत एव वाच्यवाचकयोः सर्वदे तद्योगिनः विश्वस्य सकलतत्त्वोन्मेषतनयोः उन्मेषोन उन्मेष सकलतत्त्व उन्मेषोन उन्मेष उन्मेष उन्मेषोनतयोः उन्मेषा ऊनतया सकल तत्वोन्मेष ऊनतयोः इच्छा प्रथमा शक्तेः प्रसरः इकारः तत्प्रभविष्णुत्वम् ईशनम् ईकारः ततः सकल तत्वानाम् उन्मेष स्फुरणमुत्पत्तिरुकारः। ये तंत्रालोकस्य प्रथमे आहनिके ज्ञान इच्छा क्रिया आकार इत्यादि क्रमेण इच्छा शक्ति ही इच्छादि शक्तीनाम उन्मेषः कथं भवति तत्सर्वम् अनेन क्रमेण अत्र किमपि साम्यं वर्तते। ये तो ये यद्यपि प्रपञ्चसारकारः माहेश्वरामणिभक्तस्य पूर्ववर्ती वर्तते तत्किन्तु अस्य टीकाकारः निटिलानन्दस्वामी मन्ये उत्तरवर्ती वर्तते। तेन उत्तरवर्तिना किमपि शैवशास्त्रादपि सिद्धान्तः आनीतम्। तत्प्रभविष्णु ईशनम् ईकारः ईकारः ततः सकलतत्त्वानाम् उन्मेषस्फुरणत्वम् उत्पत्तिः उकारः तेषामेव तद्वैलोम्येन ऊनतासंहृतिरूकारः। पदाः पृथिव्यादिवलयात् इति शिवस्यैव अविद्यावशाद् अवस्थाभेदा एत आनन्दादयः एते आनन्दादयः इति अवस्था ग्रहणम्। अवशिष्ट तत्वावस्थारूपाणि इति शिवाः तावद् अनुत्तराः प्रथमं तत्त्वं ततः तस्य आनन्दलक्षणा शक्तिः ततः इच्छा सदाशिवः ईशनमीश्वरत्वं तदुन्मेष ऊनता च विद्यातत्त्वमेव ततो अवशिष्टानि तत्त्वानि मायादीनि तदवस्थारूपाणि अवशिष्टानि तत्र तदवस्थारूपाणि इतराक्षराणि च कादीनि 35 मायादि तत्त्वाक्षराणि तेषामपि 35 तत्त्वा 35 संख्या संभवान् मायातः पूर्वम् आत्मतत्त्वं पुलितेरुत्तरत्वं त्रिगुणतत्त्वम् ईकारस्तेषां गुणव्यतिकरजन्यभेदावस्थारूपः षकारस्य पञ्चीकृतावस्थारूपः इति तेषां तत्त्वानां परसामान्येन चिशक्तिमात्रेण अंतस्फुरत्वोपलक्षणं विच्छादि विशिष्टं शिवशक्ति तत्त्वमेव। लिरीवर्णादि चतुष्टयम् न तत्त्वान्तरम् लिरीवर्णादि चतुष्टयम् तत्र आनन्देच्छादि योग रूपम् एकारादि चतुष्टयम् तथाविधस्य आदितत्वस्य कादितत्वसंहारावस्थारूपोऽनुस्वारः तत्सर्गावस्थारूपो विसर्जनीयः न तु तत्त्वान्तरम् इति। इदानीं ऋकारादि वर्णादि चतुष्टयम् तत्त्वान्तरं न भवति तत्र आनन्देच्छादि रूपयोग रूपम् एकारादि चतुष्टयं वर्तते तथाविधस्य आदितत्वस्य कादितत्वसंहारावस्थारूपो नस्वारः तत् सर्गावस्थारूपो विसर्जनीयः न तु तत्त्वान्तरम्। तत्र कारीणि साक्षादेव अवशिष्टतत्त्वरूपाणि तेषां सामान्यमात्रं रीवर्णादिचतुष्टयम् तस्य संहारसर्गावस्थौ बिन्दुविसर्गौ शक्तिसदाशिवयोगमात्रम् एकारादिचतुष्टयम् इति तानि अपि तत्त्वाक्षराणि स्युः। तो अकिञ्चिदकराणि इति न किञ्चिदपि साधयितुं समर्थानि स्वयं साध्यत्वात् शिवतत्त्वस्य भोगमोक्षार्थतया मायादितत्त्वसिद्धये शक्तिकलापयोगा तत्र
एतेषाम् अक्षराणां एकारा अकिञ्चितकराणि अकिञ्चितकराणि नपुंसकस्वरनिर्वचनं नपुंसकस्वराणां अयनस्थितिकथनं अच्छा अग्रे सप्तमे श्लोके भगवान् आदिशंकरः लिखति चतुर्विंशतितत्त्वाख्यास्तस्माद्वर्णाः परे क्रमात् तेन स्पर्शाक्षरा सौरा प्राणाग्न्यनी अनिलाम्बु अनिलाम् अनिलां मुखात्मका अनिलाम्बुर अनिलाम्बु अनिलाम्बु अनिलाम्बुखात्मका खकारः आकाशः व्यापकाश्च तिवर्गा स्युः तथा पंचविधेयतः तो एवं आहत्य एभ्यः अपि पंच सौरवर्णानां पंचभूतात्मकत्वम् इति लिखितम्। ये शिवतत्त्वस्य भोगमोक्षार्थतया न किञ्चित् साधयितुं समर्थ अकिञ्चितकराणि स्वरेषु अकार एव तावत् पुरुषः एकार एव स्वरेषु अकार एव तावत् पुरुषः स्वयं साधकत्वात् आकारादिपञ्चकं स्त्री तदर्थ साधक साधनशक्तित्वात् एकारादि चतुष्टयम् अपि स्त्री एव तद्योगरूपत्वात् बिन्दुविसर्गौ तु मायादि मायादि अचिनमात्र स्फूर्ति दशायां ऊनतो दशायाः सूनतोन्मेषरूपत्वात् दशायाम् ऊनतोन्मेषरूपत्वात् स्त्रिया एव व्यञ्जनमात्रलक्षणं तु रिवर्णादिचतुष्टयं साधकतदीयसाधनशक्तित्वाभावेन स्त्री पुंस्त्वाभावात् नपुंसकम् इति व्यञ्जनानाम् अपि एवं नपुंसकत्वम् एव पृथिव्यादिविलयाद् इत्यनेन एतदुक्तं कृत्स्नस्य शक्त्यादिसाधनपरिग्रहफलस्य जातत्वात् साधनान्तरा सम्भव एव तत्र द्वितीयः पक्षः अत्र आसीत् ये अकारस्य एव पुंरूपत्वम् अन्येषां नपुंसकत्वम् इति आद्यन्तस्वरषटकास्य मध्यमं यच्चतुष्टयं वर्णानामागमधनैः नपुंसकम् ईरितम् आगमधनै नपुंसक इति ईरितं तत्र अकिञ्चित् उन्मेषोकारानन्तरं ऊनता उकारावस्थायां पृथिव्यादिविलयाद अवशिष्टानि तत्त्वावस्थारूपाणि अक्षराणि अकिञ्चितकराणि नपुंसकशब्दनामेषु उच्यन्ता तत्र येषां क्वचित् उपयोगिता नास्ति अकिञ्चितकरत्वात् येषाम् अभिधा भवति नपुंसकम् मूले तत् नपुंसकं नयसमासेन नपुंसकत्वं नाम भवति पुंस्त्वाभावः तत्र स्त्रियः नपुंसकः कथं न भवन्ति नपुंसकम् इति पदेन पुंस्त्वं निवार्यते स्त्रीत्वं नहीं जी रामचंद्र महाभागा आचार्य तदेव स्यात् तत्तक्षे तत्र निक्षिप्तत्वात् पुंस्त्वं निषिध्यते स्त्रीत्वं न निषिध्यते तत्र न च विधीयते अतः पुंस्त्वनिषेधेन स्त्रीपक्षे तेषां निक्षेपः कर्तुं शक्यते रूढी वर्तते नपुंसक इति पदं नपुंसकेषु एव यद्यपि स्त्रीषु तत्र नास्ति किमपि नाम
तत्र स्त्रीभावस्य तत्र व्यक्तत्वेन गृह्यमाणत्वात् लोकेऽपि तादृशे एव गृह्यते किञ्चिदंशेन तादृशभावः एव तत्र अवलोक्यते। स्त्री पुरुष भागयोः इत्यादिना दक्षोत्तरस्य स्थे प्राणाख्य देहस्य दक्षिणोत्तर भागाविधानं तेन दक्षिणवामाख्यो भागो पुंस्त्री विशेषौ इति उत्तरपटले अवगमात् तयोः पुंस्त्री भागत्वम् तयोर्मध्यभागः सुषुम्ना भवति स नपुंसकभावः तर्हि नपुंसके यदानीं स्वरः चलति सुषुम्नायां तदानीं किमपि न क्रियते यदानीं दक्षिणस्वरः चलति तदानीं क्रूरकर्मसु यत्र बलादि पौरुषम् अपेक्षते तत् उत्साह बल बल यत् बलानां बलपूर्वकं यत् क्रियते तद् दक्षिणे भागे सौम्ये सति सौम्यभागे सौम्यकर्मणाम् और दक्षिणे इदानीं मध्यनाड्यां प्राणः प्रवहति तदानीं किमपि न क्रियते तो अकिञ्चित्करत्वात् इत्यस्य ईदृशोऽप्यर्थः समीचीनम् वर्णचतुष्कस्य अपि एतदेवाधिकरणं योषिदादिषु तत्र न भवति नपुंसक इति उक्ते सति पुंस्त्वाभावः स्त्रीत्वाभावश्च भङ्ग्या भवत्येव अर्थगत्या एव नपुंसके स्त्रीत्वमपि निषिध्यते पुंस्त्वमपि निषिध्यते आचार्य सत्यमस्ति किन्तु भावभङ्गिमापि किञ्चित् सादृश्यम् अवलोक्यते। तत्र एकः कश्चित् सूत्रमपि वर्तते स्त्रीपुंवच्च पुमान् स्त्रियः तेषां विनियोगं महा यदुक्तं विदर्शेत् तदानीम् इत्यादि ह्रस्वदीर्घाणाम् उदयाविधेनात् येषाम् अपि उदयसिद्धिः एतत् नपुंसकानां क्वचित् ये गुरुत्वं प्रसिद्धं किम् श्रुति स्मृति इतिहास पुराणादिषु क्योंकि देवेंद्र मिश्र आवादा गुरु चरणे प्रणम्यन्ते चरणेषु गुरूणां एका प्रशस्तिः वर्तते श्लोके आज्ञा यस्यादिर् तत्र नो नपुंसं न च स्त्री नाकारो नो विकारो न हि जनिमरणं नास्ति पुण्यं न पापं नो तत्त्वं तत्त्वमेकं सहजसमरसं सद्गुरुं तं नमामि तत्र नो नपुंसं न च स्त्री पुंसः अपि नास्ति स्त्री अपि नास्ति तत्र ब्रह्मपदे ये नपुंसकत्वं तु केवलं व्याकरणदिशा एव भवति आज्ञास्वान्तन नो नपुंसं न च स्त्री नाकारं नो विकारो न हि जनिमरणं नास्ति पुण्यं न पापं तो योषिदादीनां तत्र गुरुत्वं तु न भवति भवति वा न भवति सम्पद क्वचित् एवम् ऐलविषये तु प्रसिद्धं तो ऐलः नपुंसकः न आसीत् ऐलः स षण्मासं यावत् स्त्री भवति षण्मासं यावत् पुरुषः भवति तस्य ऐलः को राजा आसीत् बुधस्य ऐलः पुरुरवा इत्यस्य इला सा एव ऐला पुरुरवा तस्य सशप्तः स्त्री अपि आसीत् पुरुषः अपि आसीत् तो तेषां गुरुत्वं न प्रसिद्धं स तु राजा आसीत् आज्ञा तो शासकत्वम् अपि तेषां न भवति आज्ञा नो नपुंसं न च स्त्री यस्यान्तरनादिमध्यं न हि करचरणं नाम गोत्रं न सूत्रं नो जातिर्नैव वर्णं न भवति पुरुषो नो नपुंसं न च स्त्री अत्र पुरुषत्वं निषिध्यते गुरुः पुरुषः अपि न भवति स्त्री अपि न भवति नपुंसकः अपि न भवति अर्थात् एतत्र लिङ्गादि अतीतः नो नपुंसं नो नपुंसः न च स्त्री गुरूणां गुरुपुरुषः अपि न भवति स्त्री अपि न भवति नपुंसकः अपि न भवति
नो तत्त्वं तत्त्वमेकं सहज तत्त्वं नो तत्त्वं तत्त्वातीतः सहज समरसं सद्गुरुं तं नमामि। तो तत्र एवं कुंभे के कैश्चित् किन्नराणामपि जगद्गुरुपदेऽभिषेकः कृतः। तो केषां च ते गुरवः भविष्यन्ति कश्चित् एतासां शिष्यः भविष्यति इत्यपि निर्णेतुं न शक्यते। ये तो द्रव्यम गृहीत्वा सांप्रतम यमपि अभिषिञ्चन् हायम कमपि यः अधिकं द्रव्यम ददाति सा तु शंकराचार्यः पदं प्राप्नोति या तदधिकं तज्जगद्गुरु न्यूनं ददाति ब्रह्मार्पि पदमपि अल्पं सांप्रतं स्वामिपादा तत्र तु महां ब्रह्मर्षि महदं महां ब्रह्मर्षि पदम तत्र काशी विद्वत् परिषदः तेषां ब्रह्मर्षीणां महाब्रह्मर्षि पदं लक्ष रूप्यकाणि गृहीत्वा दत्तम्। एकलक्षपदानि प्रातिस्विकं भवति अथवा सर्वान् आहत्य लक्षरूप्यकाणि तत्र सदस्याः सन्ति ये दिनेश महाभागानां जानकारी अधिकं वर्तते। तो सर्वेषां कृते आहत्य एकलक्षरूप्यकाणि प्रति स्वामिपादा प्रतिस्विकम् पृथक पृथक अन्यथा तो एक लक्ष्य नेन्सा तु जगत गुरु न भविष्यत् केवलम गुरु। अच्छा तावत् एकलक्ष रूप्यकाणि दत्ते सति गुरुः दशलक्ष दत्ते सति जगद्गुरुः जगत गुरु तदधिकं शंकराचार्य सर्वे गुणा काञ्चनमाश्रयन्ते आज्ञां एकयाभणकं वर्तते यस्यास्ति वित्तं स नरः कुलीन स श्रोत्रियः स गुणवान् आज्ञां धनाढ्यः सर्वे गुणाः काञ्चनमाश्रयन्ते स एव वक्ता स च दर्शति सर्वे स एव वक्ता स च दर्शनीय सर्वे गुणाः काञ्चन। अच्छा तो तत्प्रधानाद् ह्रस्वदीर्घाणाम् उदयाविधानात् येषाम् अभ्युदय सिद्धिः तेषाम् उदयाविधानादेव तेषां मंत्ररूपाणाम् उदयलाभः तत्प्रधानानां चेति शास्त्र बीजादिग्रहणम्। स्वामिपादा तत्र इंग्लैंड देशे तु प्रशासिका महिला एव भवति। महिला आसीत् इदानीं सा पञ्चत्वं गता तस्याः सूनुः इदानीं सम्राट् वर्तते। आज्ञा शताधिकं वर्षाणि यावत् राज्य तत्र सिंहासनम् अलङ्कृतवती। महिला आसीत् स्त्री भवति साम्राज्ञी आज्ञा महाराज्ञी सम्राट् भवति पुरुषः। अनयोः यत् पुरुषः स्यात् स्त्री वा स्यात् नपुंसकस्य क्वचित् राज्यादिकं धर्म कार्येपि अधिकारः नास्ति यज्ञयागादौ अधिकारः नास्ति। तत् केनचित् धर्मशास्त्रे लिखितं केनचित् तत्र कर्म परिपाकेन कर्म विपाकेनैव नपुंसकाः भवन्ति। ये क्वचित् एवं लिखितं ये येषां वृषभादीनाम् अण्डच्छेदनं कुर्वन्ति बधिया इति नामधेया कुर्वन्ति। दक्षिणसङ्क्रमण इति दक्षिणायनारम्भ उक्तः एवम् अनुत्तरसङ्क्रम इति अत्र अयं विभागः। तत्र प्राणः शिवस्वरूपे प्राणः प्राणस्य सञ्चारः कस्मिन् नाड्यां भवति दक्षिणसङ्क्रमण दक्षिणायनम् आरभ्य दक्षिणभागे और अत्र वामनासायां नासापुटे भवति उत्तरसङ्क्रमणम्। अत्र अयं विभागः प्राणस्य उत्तरभागसञ्चारिणो यदा दक्षिणभागप्रेप्सया सुषुम्नायां तन्मूलाधारे वृत्तितया केषाञ्चित् मते यद्यपि प्रपञ्चकारस्य मतेपि एवं नास्ति किन्तु प्राणस्य
प्राणस्य स्थानं सुषुम्नायाः स्थानं मूलाधारे वर्तते। भागवतक्रमे तु तत उदाद हृदयमारुणयोदहरं तत उदगादनं तव धाम शिरः परमं पुनरिह यत् समेत्य न पतन्ति कृतान्तमुखे तत्र हृदयात् लंबिकाग्रम और भ्रूमध्य कपाल जपोह्य शीर्ष कपालम एवं लिखित। जपोह्य शीर्ष कपालम एतद्द्वारा प्रापद्यत इति उपनिषदः। अत्र प्राणस्य के हठयोग प्रतिविगायां और एतेषां मते मूलाधारे सुषुम्ना भवति। मूलाधारे वृत्तिः तदा तस्य प्रवेश प्रधान रीकारो निष्क्रमण प्रधान इतरः। तथैव तु रीकार सुषुम्ना भवति रीकारः रि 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 लिरि लिरि परवशिष्टानां ह्रस्वाः भवन्ति पुरुषात्मकाः दीर्घाः भवन्ति स्त्रियात्मकाः अतएव वामनासायां येषां सञ्चारः भवति। तस्यैव च उत्तरभागप्रेरणया प्रेप्सया यदा सुषुम्नायां तन्मूलाधारे वृत्तिः तदा तत्र प्रधानात् आकारो निष्क्रमणप्रधान इकरै। अत दक्षोत्तरस्य इत्यर्थस्य अर्थान्तरम् आह अयने अपि इति। समप्रकृतेर्नाडी पञ्चकपरिमितोऽयम् अयनकालः इति अभिप्रायेणाह बाह्यघटिका पञ्चसेना। अस्य विस्तरः वः तस्मिन् नाड्यां सति घटिका पर्यन्तं प्राणस्य सञ्चारः भवति इति श्वः अध्यक्ष श्वः विचारयिष्यामः। ये मक्लेश महाभागा भवतां ततः पिलाहलः आगच्छति। ओम नमोऽहं पदार्थाय लोकानां सिद्धि हेतवे सच्चिदानंदरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थावभात। जी नारायण विश्रिक्तोन नारायण नारायण ओम चंद्र नगरी